अथ चतुर्थाष्टके प्रथमोऽध्यायः। हरिः ओम्। ॐ त्वामगने हविष्मन्तो देवं मरतासईळते मन्ये त्वा जातवेदसंसहव्यवक्ष्यानुषक अग्निर्होतादास्वतः क्षयस्य वृक्तबर्हिषः संयज्ञासश्चरन्ति यं संवाजासश्रवस्य वाः उत स्मयं शिशुं यथा न वञ्जनिष्टारणी धरतारं मानुषीणां विशामग्न्यो स्वध्वरम् उत स्मादुर्गृभीयसे पुत्रो नौफार्याणां पुरूयोदग्धासिवनाग्ने पशुर्नयवसे अधस्मयस्यार्चयः सम्यक् संयन्ति धूमिनाः यदि महत्रितो दिव्युपधमातेव धमाति शिशीतेध्मतरी यथा तवाहमग्न ऊतिभिरं मित्रस्य च प्रशस्तिभिः द्वेषो युतो न दूरितातुर्याममर्त्यानां तन्नो अग्ने अभीनरो रयं सहस्व आभरा सक्षेपयत्सपोषयद्भुवद्वाजस्य सातय उतैधि पृत्सुनो वृधे अग्न ओजेष्ठमाभरद्युम्नमस्मभ्यमध्रिको प्रणो रायापरीणसारत्सिवाजाय बन्धाम् त्वन्नो अग्ने अद्भुतक्रत्वा दक्षस्य मोहना त्वे असुरीयामारुहत्क्राणामित्रो न यज्ञियाः त्वन्नो अग्न एषाङ्गयं पुष्टिं च वृधया ये स्तोमेभिः प्रसूरयो नरो मघान्यानशुः ये अग्ने चन्द्रते गिरश्चुम्भञ्जश्वराधसः शुष्मेभिः शुष्मिणो नरो दिवश्चिद्येषां बृहत्सुकीर्तिर्बोधोतित्मना तवत्ये अग्ने अर्चयो भ्राजन्दो यन्ति तृष्णया परिज्मानो न विद्युतस्वानो रथो न वाजयुः नूनो अग्नऊतये सबाधसश्चरातये अस्माकाशश्च सूरयो विश्वा आशास्तरीषणि त्वन्नो अग्ने अङ्गिरस्तुतस्तवान आभरा होतर्विभ्वासः रयों स्तोतृभ्यस्तव सेचन उतैधि पृत्सुनो वृधे जनस्य गोपाजनिष्टजाग्रो विरग्निस्सु दक्षस्सु विताजनव्यसे घृतप्रदीको बृहतादि विस्पृशाद्युमद्विभाति भरतेभ्यः शुचिः यज्ञस्य केतुं प्रथमं पुरोहितमग्निन्नरस्त्रिषहस्थे समीधिरे इन्द्रेण देवैः सरथं सबर्हिषिसीदन्यहोताय रथाय सुक्रतुः असमृष्टो जायसे मात्रो शुचिरं मन्द्रः कविरुदतिष्ठो विवस्वतः घृतेन त्वा वर्धयन्नग्न आहुतधूमस्ते केतुरभवद्दिविश्रितः अग्निरनो यज्ञमुपवेतु साधुयाग्निन्नरो विभोरन्ते गृहे गृहे अग्निर्दूतो अभवद्धव्यवाहनोऽग्निं व्रूणानावृणते कविक्रतुम् तुभ्येदमग्ने मधुमत्तमं वचस्तुभ्यं मनीषा इयमस्तु संहृदे त्वाङ्गिरस्सिन्धूमिवावनीर्महीराप्रूणन्ति शवसा वर्धयन्ति च त्वामग्ने अङ्गीरसो गुहाहितमनवविन्दाञ्छिश्रियाणं वने वने स जायसे मत्स्यमानः सहो महत्त्वामाहुः सहसस्पुत्रमङ्गिरः प्राग्नये बृहते यज्ञियाय ऋतस्य वृष्णे असूराय मनमा घृतन्न यज्ञास्ये सुपूतङ्गिरं भरे वृषभाय प्रतीचीम् ऋतञ्चीकित्व ऋतमिच्चीकिध्यऋतस्य धारा अनुतृह्निपूर्वीः नाहंयातुं सहसा नद्वयेन ऋतं सपाम्यरुषस्य वृष्णाः कयानो अग्न ऋतयन् ऋतेन भुवो न वेदा उचथस्य नव्याः वेदा मे देव ऋतुपाऋतूनान्नाहं पतिं सनितुरस्य रायः केते अग्नेरिपवे बन्धनासः केपायवः सनिषन्तद्युमन्ताः चेधासिमग्ने अनृतस्य पान्तिक आसतो वच सस्सन्ति गोपाः सखायस्ते विषूणा अग्न एते शिवासः सन्तो अशिवा भूवन् अधूर्षतस्वयमेते वचोभिरर्यूयते विरुजनानि ब्रुवन्ताः यस्ते अग्ने नमसा यज्ञमीट्ट ऋतं सपात्यरुषस्य वृष्णाः तस्य क्षयः पृथुरा साधुरेतु प्रसरस्राणस्य नहुषस्य शेषाः अर्चन्तस्त्वा हवामहेऽर्चन्तः समीधीमहि अग्ने अर्चान्तौतये अग्ने स्तोमं मनामहे सिध्रमद्यदि विस्पृशाः देवस्य द्रविणस्य वाः अग्निरजूषतनो गिरो होतायो मानुषेष्वा सजक्षद्दैव्यञ्जनम् त्वमग्ने सप्रथासि जुष्टो होतावरेण्यः त्वया यज्ञं वितन्वते
त्वामग्ने वाजसातमं विप्रावरधन्ति सुष्टुतम् स नो रास्वसुवीर्यम् अग्ने नेमिररां इव देवांस्त्वं परिभूरसि आराधश्चित्रमृञ्जसे अग्निं स्तोमेन बोधय समिधानो अमर्त्यम् हव्या देवेषु नो दधत तमध्वरेष्वीळते देवं मरता अमर्त्यम् यज्येष्ठं मानुषे जने तं हि शश्वन्त ईळते सृजा देवं हृतश्च्युताम् अग्निं हव्याय वोढवे अग्निरजातो अरोचदघ्नन्दस्यूञ्ज्योतिषातमाः अविन्दद्गापस्वाः अग्निमीळेऽन्यङ्कविङ्घृतपृष्ठं सपर्यदा वेतु मे शृणवद्धवम् अग्निङ्घृतेन वावृधुस्तोमेभिर्विश्वचर्षणिम् स्वाधीभिरौवचस्युभिः प्रवेधसे कवये वेद्याय गिरम् हरेशसे पूर्व्याय घृतप्रसत्तो असुरस्सुषेवो रायोधरताधरुणो वस्वो अग्निः ऋतेन अरतन्धरुणम् धारयन्त यज्ञस्य शाके पौरमे व्योमन्न दिवो धर्मन्धरुणे सेदुषो नृञ्जातैरजाताम् अभियेन नक्षुः अंहो युवस्तन्वस्तनवते विवयो महद्दुष्टरम् पूर्व्याय स संवतो नवदातस्तुतुर्यात् सिंहन्न क्रुद्धमभितः परिष्ठुः माते वयद्भरसे पप्रथानो जनञ्जनन्धायसे चक्षसे च वयो वयोजरसे यद्दधानः परित्मना विषूरूपो जिगासि वाजोऽनुते शवसस्पात्वन्तमुरुन्दो गन्धरुणम् देवरायः पदन्नतायुर्गुहा दधानो महोराये चितयन्न त्रीमस्पः बृहदवयो हि भानवेर्चा देवायाग्नये यं मित्रन्न प्रशस्तिभिरमरता सोदधिरे पुरः सहिद्युभिर्जनानां होता दक्षस्य बाह्वोः विहव्यमग्निरानुषग्भगो नवारमृण्वति अस्य स्तोमे मघो नः सख्ये वृद्धशोचिषः विश्वायस्मिन् तु विश्वणि समर्ये शुष्मादधुः अथाईशग्नेषां सुवीर्यस्य मोहनाम् तमिद्यौह्वन्नरोदसी परिश्रवो बभूवतुः दून एहि वार्यमग्ने गृणान आभरा ये वयं ये च सूरयः स्वस्ति धामहे सचोतैः पृत्सुनो वृधे आयज्ञैर्देवमरत्य इत्थातव्यां समूतये अग्निङ्कृते स्वध्वरे पूरुरीळितावसे अस्य हि स्वयशस्तर आसावीधर्मन्मन्यसे तन्नाकञ्चित्रशोजुषम् मन्द्रम् परो मानीषया अस्य वासा उ अर्चिषाय आयुक्ततुजा गिरा दिवो न यस्य रेतसा बृहच्छोचञ्चर्चयाः अस्य क्रत्वा विचेतसो दस्मस्य वसुरथ अधा विश्वासु हव्योऽग्निर्विक्षु प्रशस्यते नून इद्ध्वार्यमासा शोचन्तु सूरयाः ऊर्जो नपादभिष्ट ये पाहि शग्धि स्वस्तय उतैधि पृत्सुनो वृधे प्रातरग्निः पूर्वप्रियो विशस्तवेतातिथिः विश्वानयो अमर्त्यो हव्यामर्तेषु रण्यति द्विताय मृक्तवाहसे स्वस्य दक्षस्य मोहना इन्दो सधत्तानुषक्स्तोताजित्ते अमर्त्या तं वो दीर्घायुषोजुषङ्गिराहुवे मघोनाम् अरिष्टो येषां रथो व्यश्वदावन्नीयते चित्रा वा येषु दीधितिरासन्नुक्था पान्ति ये स्तीर्णम् बर्हिस्वरन्नरे श्रवांसि दधिरे परि ये मे पञ्चाशतन्ददुरश्वानां सधस्तुति द्युमदग्ने महिश्रवो बृहत्क्रोधिमघोनान्द्रवदमृतनृणाम् अभ्यवस्थाः प्रजायन्ते प्रवौरैर्वौरिश्चीकेत उपस्थे मातुर्विचष्टे जुहुरे विचितयन्तो निमिषन्द्रम्णम् बान्ति आदृढाम्बुरम् विविशुः आश्वयित्रेयस्य दन्तवोद्युमदवरधन्तकृष्टयाः निष्कग्रीवो बृहदुक्थ एनामध्वानवाजयुः प्रियन्दुग्धन्नकाम्यमजामिजाम्योऽस्य च घर्मो न वाज जठरो दब्धः शश्वतोदभाः क्रीडन्नो रश्म आभूवः सम्भस्मना वायुना वेवीदानः ता अस्य सन्धृषजो न तिग्मास्तु संशिता वक्ष्यो वक्षणे स्थाः यमग्ने वाजसातमत्वञ्चिन्मन्यसेरयम् तन्नो गीर्भिश्रवायन् देवत्रापनयायुजम् ये अग्ने नेरयन्ति ते वृद्धा उग्रस्य शवसः अपदवेशो अपौह्वरोऽन्यव्रतस्य सश्चिरे होतारन्द्वावृणीमहेऽग्ने दक्षस्य साधनम्
यज्ञेषु पूर्व्यङ्गिरा प्रयस्वन्दो हवामहे इत्था यथा तौतये सहसा वन्दिवे दीवे राय ऋताय सुक्रतो गोभिष्याम सधमादो वीरैः स्याम सधमादाः मनुष्वत्वानिधीमहि मनुष्वत्समीधीमहि अग्ने मनुष्वदङ्गिरो देवान् देवयते योजा सोमहिमानुषे जने अग्ने सुप्रीतैध्यसे सृचस्त्वायन्त्यानुषक्सुजातसर्पीरासुते त्वां विश्वे सजोषसो देवासो दूतमक्रदा सपर्यन्तस्त्वा कवे यज्ञेषु देवमीळते देवं वो देवयज्ञयाग्निमीळीतमर्त्याः समिद्धः शुक्रदीदिह्यरदस्य योनिमासदस्य योनिमासदः प्रविश्वसामन्नत्रिपदरजा पावकशोजुषे यो अध्वरेष्वीड्यो होतामनृतमो विशि न्याग्निञ्जातवेदसन्दधाता देवमृत्विजम् प्रयज्ञे त्वानुषगद्या देवव्योडस्तमः चिकित्विन्मानसन्द्वा देवम् मरतासौते वरेण्यस्य देवसय्यानासो अमन्महि अग्ने चिकिद्धियास्य न इदं वचः सहस्या तन्त्वा सुषिप्रदं पते स्तोमैरवर्धञ्जत्र योगीरिभिश्वं भञ्जत्रयः अग्ने सहन्तमाभरद्युम्नस्य प्रासहारयम् विश्वायश्चर्षणीरभ्या सावाजेषु सा सहत तमग्ने व्रतनाशहं रयं सहस्वाभरा त्वमेसत्यो अद्भूतो दाता वाडस्य गोमातः विश्वे हित्वा सजोषसो जना स्ववृक्तबर्हिषः होतारं सद्मा सुप्रियां यन्ति भार्या पुरु सहिष्मा विश्वचर्षणिरभिमाति सहो दधे अग्न एषु क्षयेष्वारयवन्नः शुक्रदीदिः द्युमत्पावकदीदिः अग्ने त्वन्नोऽन्तमौ तत्राता शिवो भवावरूथ्याः वसूरग्निर्वसुश्रवाच्छानक्षिद्युमत्तमरजिन्दाः स नो बोधिश्रुधी हवमुरुष्याणो अघायतः समस्मात् तन्द्वा शोचिष्ठति जिवस्वं नायानो नमीमहे सखिभ्यः अच्छावोऽग्निमवसे देवङ्गासि स नो वसूः रासत्पुत्ररुषोणामृता वा पर्षति द्विषः स हि सत्योऽयं पूर्वेतिद्देवासश्चिद्यमीधिरे होतारं मन्द्रजुह्वमित्सूदीतिभिर्विभावसुं स नो धीति वरिष्ठया श्रेष्ठया च सुमत्या अग्ने रायो दीदीहिनः सुवृक्तिभिरवरेण्य अग्निर्देवेषु राजत्यग्निर्मर्तेष्वाविशन् अग्निर्नो हव्यवाहनो अग्निन्धिभिः सपर्यदा अग्निस्तु विश्रवस्तमन्तु विब्रह्माणमुत्तमम् अतूर्तं श्रावयत्पतिं पुत्रं ददाति दाशुषे अग्निर्ददाति सत्पतिं सा साहयोयुधानृभिः अग्निरत्यं रहुष्यदञ्जेतारमपराजितं यद्वाहिष्ठं तदग्नये बृहदर्च विभावसो महिषीवत्वदरयस्त्वद्वाजा उदीरते तवद्युमन्तो अर्चयोग्रावे वोच्यते बृहत् उदोते तन्यतुर्यथा स्वानो अरतत्मनादिवः एवां अग्निं वसूयवः सहसारं वन्निमा स नो विश्वा अतिद्विषः परशान्नावेव सुक्रतुः अग्ने पावकरोचिषा मन्द्रया देवजिह्वयाम् आदेवानवक्ष्यक्षीजा तन्त्वा घृतस्नवीमहे चित्रभानो स्वरदृशम् देवां आवीतये वः वीतिहोत्रन्द्वाकवेद्युमन्तं समीधीमहि अग्ने बर्हन्तमध्वरे अग्ने विश्वेभिरागहि देवेभिर्हव्यदाते होतारन्द्वावृणीमहे यजमानाय सुन्वताग्ने सुवीर्यं वः देवैरासत्सिवर्हिषि समिधानः सहस्रजिदग्ने धर्माणि पुष्यसि देवानान्दूतौक्थ्याः न्याग्निञ्जातवेदसंहोत्रवाहयवेष्ठ्यम् दधाता देवमृत्विजम् प्रयज्ञे त्वानुषगज्या देवव्योडस्तमः स्तृणीतबर्हिरासदे एदं मरुतो अश्विना मित्रस्सीदन्तु वरुणः देवासः सर्वयाविषा अनस्वन्ता सत्पतिर्मामहे मे गावाचेतुष्ठो असुरो मघोनाः त्रयवृष्णो अग्ने दशभिः सहस्रैरवैश्वानरत्र्यरुणश्चिकेता यो मे शता च विंशतिं च गोनां हरीजयुक्ता सुधुरा ददाति
वैश्वानरसुष्टुतो वावृधानो अग्ने क्षत्रियरुणाय शर्मा एवाते अग्ने सुमतिं च कानो न विष्ठाय नममन्द्रसदस्युः यो मे गिरस्तु विजातस्य पूर्वीर्युक्तेनाभित्र्यरुणो गृह्णाति यो मैति प्रवोचत्यश्वमेधाय सूरये दददृचासनीयते ददन्मेधामृतायते यस्य मा परुषाश्यतमुद्धर्षयन्त्युक्षणाः अश्वमेधस्य दानाः सोमायवत्र्या शिरः इन्द्राग्निशतदावन्यश्वमेधे सुवीर्यम् क्षत्रम् धारयतम् बृहद्दिवि सूर्यमिवाजरम् समिद्धो अग्निर्दिविशोचिरश्रेत् प्रत्याङ्मुषसा मुर्व्या विभाति एति प्राची विश्ववारा नमोभिर्देवाम् ईडानाः विषाघृताचीम् समिध्यमानो अमृतस्य राजसि हविष्कृण्वन्तं सचसे स्वस्तये विश्वं सधत्ते द्रवीणं यमिनवस्यातिथ्यमग्ने निच धत्तयित्पुरः अग्ने शरध महते सौभगाय दवद्युम्नान्योत्तमानि सन्तु संजास्पत्यं सुयममाकृणुष्व शत्रूयतामभितिष्ठामहांसि समिद्धस्य प्रमाहसोऽग्ने वन्दे तव श्रियम् वृषभोद्युम्नवां असि समध्वरेष्विध्यसे समिद्धो अग्नाहुतदेवान्यक्षिस्वध्वरा त्वं ह्यहव्यवाडसि आजुहोतादुवस्यदाग्निं प्रयत्यध्वरे वृणीध्वं हव्यवाहनम् त्र्यरीयमामनुषो देवतातात्रीरोचना दिव्या धारयन्ता अर्चन्ति त्वामृतः पूतदक्षास्त्वमेषामृषीरिन्द्रासि धीराः अनुयतीं मरुतो मन्दसानमार्चन्निन्द्रं पपिवां संसुतस्याम् आदत्तवज्रमभियदह्युंहन्नपोयवीरसृजत्सरतवा उत ब्रह्माणो मरुतो मे अस्येन्द्रः सोमस्य सुषूतस्य पेयाः तद्ध्यहव्यम् मनुषेगा अविन्ददहन्नहिं पपिवां इन्द्रो अस्या आदरोदसी वितरं विष्कभायत्संव्यव्यानश्चिद्भियसे मृगङ्काः जिगरतिमिन्द्रो अपजरगूराणः प्रतिश्वसन्तमवदानवं हन्न अथ क्रतवामघवन्तुभ्यं देवा अनुविश्वे अददुः सोमपेयम् यत्सूर्यस्य हरितः पतन्तीः पुरस्सतीरुपरा एतशेकः नवयदस्य नवतिं च भोगान् साकं वज्रेण मघवा विवृश्चत अर्चन्तीन्द्रं मरुतः सधस्थे त्रयेष्टुभेन वचसा बाधतद्याम् सखा सख्ये अपचत्तूयमग्निरस्य क्रत्वा महिषा त्रिशतानि त्रिसाकमिन्द्रो मनुषः सरांसि सुतं पीबद्वृत्रहत्याय सोमम् त्रियच्छतामाहिषाणामघोमास्त्रीसरांसि मघवा सोम्यापाः कारन्न विश्वे औहन्ददेवाभरमिन्द्राय यदहिञ्जघाना उशना यत्सहस्यैरातङ्ग्रहमिन्द्रयूजुवानेभिरश्वैः वनवानोऽत्र सरथं ययाथ कुत्सेन देवैरवनोर्हशुष्णम् प्राण्यच्चकर्मा बृहः सूर्यस्य कुत्सायान्यद्वरीवो यातवेकः अनासोदस्युं वरमृणोवधेन निदुरीयोण आवृणं मृध्रवाचः स्तोमासस्त्वा गौरीवीतेरवर्धन्नरन्धयो वैदधिनाय विप्रुम् आत्वामृजिष्वा सख्याय चक्रे पचन् पक्तिरपीवः सोमामस्या नवगवासस्सुतसो मास इन्द्रं दशगवासो अभ्यर्जन्त्यर्गैः गव्यञ्चिदूरवमपि धानवन्तन्तञ्चिन्नरश्च शमाना अपौरन्न कथोनुते परिचराणि विद्वान् वीर्यामघवन्याचकरथा याचोनु नव्याकृणवश्य विष्ठप्रेदुताते विदधे शुब्रवामा एता विश्वाचक्रुवां इन्द्रभूर्यपरीतो जनुषा वीर्येण याचिन्नु वज्रिन्गृणवो दधृष्वान्नते वरतातविष्या अस्ति तस्याः इन्द्रब्रह्मक्रियमाणाजुषस्वयाते शविष्ठनव्या अकरम् वस्त्रेव भद्रा सुकृतावसूयूरथन्नधीरस्वपातक्षम् क्वास्य वीरः को पश्यदिन्द्रं सुखरथमीयमानो हरिभ्याम् यो रायावज्रीसुतसो ममिच्छन्तदो को गन्धावुरुहूत ऊदी अवाचचक्षं पदमस्य सस्वरुगरन्निधातुरन्वायमिच्छन् अपृच्छमन्याम् उत ते म आहुरिन्द्रन्नरो बुबुधाना अशेम प्रनुवयं सुते याते कृतानीन्द्रब्रवामयानि नो जुजोषः वेदद विद्वान् शृणवच्च विद्वान् वहतेयं मघवा
सर्वसेनः स्थिरं मनश्चकृषे जात इन्द्रवेशीदेको युधये भूयसश्चित् अश्मानञ्चिच्छवसादिद्युतो विविदो गवामूरवमुश्रियाणां परो यत्त्वं परम आजनिष्ठाः परावति श्रुत्यन्नाम बिभ्रत अतश्चिदिन्द्रादभयं तदेवा विश्वा अपोजयद्दासपत्नीः तुभ्येदेते मुरुतस्तु शेवा अर्चाञ्जर्कंसुनवञ्जन्धाः अहीमोहानमप आशयानं भ्रमायाभिरम्मायिनं सक्षदिन्द्राः विषूमृधो जनुषा दानमिन्वन्नहन् गवामघवन् सञ्जगानः अतरादासस्य नमूचे शिरो यदवरतयो मनावेगातुमिच्छन्न युजं हिमामक्रोथादिदिन्द्रशिरो दासस्य नमूचेर्मथायन्न अश्मानञ्जित्स्वरीयां वर्तमानं व्रचक्रिये वरोदसी मरुद्भ्याः स्त्रियो हि दासायुधानि चक्रे किं मा करन्नबला अस्य सेनाः अन्तर्ह्यख्यदुभे अस्य धेने अथोपप्रयीद्युधयेदस्युमिन्द्राः समत्र गावोभितो नवन्ते हेह वत्सैर्वियूता यदा सन्न सन्ता इन्द्रो असृजदस्य शाकैर्यदीयं सोमा सस्सुश्रुता अमन्दन् यदीयं सोमा बभृधूता अमन्दन्नरो रवीदवृषभः सादनेषु पुरन्दरः पपिवामिन्द्रो अस्य पुनर्गवामददातु श्रियाणां भद्रमिदं वृषमागने अक्रन्गवाञ्चत्वारि ददतः सहस्रा ऋणञ्जयस्य प्रयोदामघानि प्रत्यग्रभीष्मनृतमस्य नृणां सुपेश सम्मावसृजन्त्यस्तङ्गवां सहस्रैरुषमासो अग्ने तीव्रा इन्द्र मम मन्दुस्सुदासोक्तोर्व्युष्टौ परीदग्म्यायाः औच्छत्सारात्रिपरीदग्म्यायां ऋणञ्जये राजनिरुषमानाम् अत्यो नवाडीरहुरज्यमानो बभ्रुश्चत्वार्यसनत्सहस्रा चतुस्सहस्रङ्गव्यस्य पश्वः प्रत्यग्रभीष्मरुषमेष्वग्ने घर्मश्चित्तप्तः प्रवृजेयासीदयस्मयस्तमवादाम विप्राः इन्द्रो रथाय प्रवतं कृणोति यमध्यस्थानमघवा वारयन्तम् यूथेव पश्वो व्यूनोति कोपा अरिष्टो जाति प्रथमस्त्रिशासन् आप्रद्रोव हरिवो मा विवेनः पिशङ्गराते अभिनस्य च स्वा न हि त्वदिन्द्रवस्यो अन्यदस्य मेनांश्चिज्जनीवतश्च करथा उद्यत्सहस्सह स आजनिष्टदेदिष्ट इन्द्र इन्द्रियाणि विश्वा प्राचोदयत्सुदुघा वव्रे अन्तर्विज्योतिषा संवृतवत्तमो वः अनवस्ते रथमश्वाय दक्षन्त्वष्टावजरं बुरुहूतद्युमन्दं ब्रह्माण इन्द्रं महयन्तो अर्कैरवर्धयन्नः ये हन्तवा उ वृष्णे यत्ते वृषाणो अर्कमर्चानिन्द्रग्रावाणो अतीतिः सजोषाः अनश्वासो ये पवयो रथा इन्द्रेषिता अभ्यवरतन्तदस्योनाम् प्रते पूर्वाणि करणानि वोचं प्रनूतनामघवन्या च करथा शक्ति वो यद्विभरारोदोऽसि उभे जयन्नपोमन वेदानुचित्राः तदिन्नुते करणन्दस्म विप्राहि यद्घ्नन्नोजो अदरामीमीथाः शुष्णस्य चित्परीमाया अगर्भणाः प्रपित्वय्यन्नपदस्यों वरसेधः त्वमपो यदवेतुर्वशाया रोमयस्सु दुःखाः पार इन्द्रा उग्रमायातमवह कुत्संहयद्वामुशनारन्ददेवाः इन्द्राकुत्सावह मानारथेना वामत्या अपि करणे वहन्तु निःशीमद्भ्योऽधमाथो निःषधस्थान्मघो नो हृदो वरथस्तमांसि वातस्य युक्तान् स्युजश्चिदश्वान् कविश्चिदेशो अजगन्नवस्युः विश्वे ते अत्र मरुतः सखाय इन्द्रब्रह्माणि तमीषीमवरधन् सूरश्चिद्रथं परीतग्म्यायां पूर्वङ्करदुपरञ्जूजुवांसम् भरच्चक्रमेतोषः संव्रीणाति पुरोदधत्सनिष्यति क्रतुन्नः आयञ्जनाभिचक्षे जगामेन्द्रस्सखायं सुतसोममिच्छन् वदन्ग्रावाववेदिं भ्रियाते यस्य जीरमध्वर्यवश्चरन्ति ये चाकनन्तचाकनन्तनूते मरतामृतमोते अंह आरन्न वावन्ध्यज्यों वरुतते शूधेषु योजनेषु येषु ते स्याम अदरदरुत्समसृजो विखानित्वमरण्यवान् बद्बधानाम् अरम्णाः महान्तमिन्द्रपर्वतं व्यदवसृजो विधारा अवदानवं हन्न त्वमुत्सामृतभिर्बद्बधानाम् अरंहौधः पर्वतस्य वज्रिन्नाम्
अहिञ्जिदुग्रप्रयूतं शयानञ्जघनवामेन्द्रदवीषीमहत्थाः त्यस्य च न महतो निरमृगस्य वधरजघानदवीषीभिरिन्द्राः ये कैदप्रतिरमन्यमान आदस्मादन्यो अजनिष्टतव्यान् त्यञ्चीदेषां स्वधया मदन्तम्यहो न पातं सुरधन्तमोकाम् वृषप्रहरमादानवस्य भामं वज्रेण वज्री निजघानशुष्णम् त्यञ्चीदस्य क्रतोभिरनिषत्तममर्मणो विददिदस्य मरमा यदीयं सुक्षत्रप्रभृतामदस्य युयुत्सन्तन्दमासि हर्म्येधाः त्यञ्चीदित्थाकत्पयंशयानमसूर्येतमासि वावृधानम् तञ्चिन्मन्दानो वृषभस्तु तस्योच्चैरिन्द्रोऽपपूर्यादघान उद्यदिन्द्रो महते दानवायवधर्यमिष्टसहो अप्रोतीतम् यदीयं वज्रस्य प्रभृतौ दधाव विश्वस्य चन्तोरोधमञ्चकार त्यञ्चिदर्णं मधुपंशयानमस्य नवं वव्रं मह्याददुग्रह अपादमत्रं महतावधेन नुदुरीयो न आवृणं मृध्रवाचम् को अस्य शुष्मन्दवीषीं वरात एकोधना भरते अप्रतीतः इमे चीदस्य जरयसो नु देवी इन्द्रस्य उजसोऽभ्यसा जिहाते न्यस्मै देवी स्वधीतिर्जिहीत इन्द्राय गातुरुषती ये मे संयतोजो युवते विश्वमाभिरनुस्वधावने क्षितयो नमन्त एकन्नत्वा सत्पतिम्बाञ्च जन्यञ्जातं शृणोम्येष संजनेषु तं मे जगृभ्राशसो न विष्ठन्दोषावस्तोरवमानास इन्द्रम् एवाहित्वा मृतुधायातयन्तं मघाविप्रेभ्यो ददतं शृणोमि किन्ते ब्रह्माणो गृहते सखायो ये त्वायानि दधुः कामामिन्द्र इति चतुर्थाष्टके प्रथमोऽध्यायः।